अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। एक मेसेज स्थापयतु गणे वर्गः आरब्धः इति। आम्। अहमद्य एतत् न कृतवान् अद्य वर्गः, परन्तु तत् प्रतिवारं वक्तव्यं नास्ति खलु मया। वर्गः तु भवत्येव, यदि नास्ति चेत् सूचनीयमस्ति, अस्ति चेत् किमर्थं सूचनीयं? प्रतिदिनं अहं कदाचित् प्रेषयामि यदा वर्किङ्ग् डेस् भवति कार्यालयतः, अन्यथा तु तस्य आवश्यकता नास्ति। यदि वर्गः न भवति तर्हि अहं सूचयामि न इति, अन्यथा तस्य आवश्यकता नास्ति प्रतिवारम्। अस्तु, वयं कियत् पर्यन्तम् आगतवन्तः? 40तम कारिका समाप्ता। सत्यं न? आम्, समाप्ता। 40। तर्हि अस्माकम् आगमस्य श्रेष्ठता विषये तत्र प्रतिपादनं चलति। गतदिवसे तु अस्माकं केनापि कारणेन तद् वर्गः तत्र मध्ये स्थगितः। अस्तु, एकनिमेषम्। इदं पुण्यमिदं पापम् इत्येतस्मिन् पदद्वये आचण्डालं मनुष्याणाम् अल्पं शास्त्रप्रयोजनम् इति तावत्पर्यन्तम् अस्माकं चर्चा जाता। तदनन्तरम् इदानीं विषयः स एव चलति। तत्र भवन्तः जानन्ति, अहं तद्दिने उक्तवान् कदा पर्यन्तम्, इदानीं 37 आरभ्य सः एव विषयः चलति। अनुमानापेक्षया 37 तः वेदमूलक आर्ष ऋषीणाम् आगमः अस्ति, तस्य आगमज्ञानस्य श्रेष्ठता इति विषये अस्माकं विवरणं चलति। तर्हि तत्र 37, 38, 39, 40 इति चतस्रः कारिकाः समाप्ताः। इतोपि तिस्रः कारिकाः तमेव विषयं तत्र अग्रे अनुवर्तते। तत्र अग्रिमां कारिकां पश्यामः। किञ्चित् ते सरलविषयाः, एवं बहु शास्त्रविषयः इति नास्ति। पुनरपि एकवारं तत्र एवम् अग्रिमकारिका अस्ति। अग्रिमकारिकायाम् आगमज्ञानस्य आगमप्रामाण्यस्य किं नास्ति इति, तत्र हेतुवादेन तस्य बाधा न भवति इति प्रमाणयितुं पुनरपि अग्रे स एव विषयः अनुवर्तते। तत्र एवमस्ति, तत्र विषयस्य अनुवर्तनमस्ति, अन्यथा नवीनं किमपि नास्ति। स एव विषयः अनुवर्तते। अपौरुषेय आगमप्रामाण्यं शब्दः, तत्र आगमप्रामाण्यं नाम तद् वस्तुतः किमस्ति, एतदस्ति इत्युक्ते तद् आगमप्रामाण्यं यदस्ति तद् हेतुवादेन, आगमप्रामाण्यं तु अपौरुषेयमस्ति, अपौरुषेयम् आगमप्रामाण्यं, तस्य हेतुवादेन बाधा न भवति, हेतुवादेन तस्य बाधा न भवति इति दर्शयितुं पुनरपि अग्रिमा कारिका तत्र किमस्ति, अहं कारिकां पठामि, तदनन्तरं वयम् अग्रे गच्छामः। चैतन्यमिव यश्चायम् अविच्छेदेन वर्तते आगमस्तमुपासीनो हेतुवादैर्न बाध्यते। पुनरपि एकवारं पठामः। चैतन्यमिव यश्चायम् अविच्छेदेन वर्तते
अविच्छेदेन वर्ते। अविच्छेदेन वर्तते। आगमस्तमुपासीनो आगमस्तमुपासीनो आगमस्तुपासीनो हेतुवादैर्न बाध्यते। हेतुवादेर्न बाध्यते। हेतुवादेर्न बाध्यते। तर्हि तत्र एवमस्ति, वयं तस्य पदच्छेदं पश्यामः। तस्य अवतारिकां तु अहम् उक्तवान्। एवम् अनुमानस्य आगमस्य प्रामाण्यं तर्केण वा अथवा अनुमानेन वा तद् न भवति। तर्हि तर्कापेक्षया आगमः प्रबलः अस्ति, स्वतःप्रमाणः अस्ति इति वयं पूर्वम् उक्तवन्तः। स्वतःप्रामाण्यम् अस्ति। तत्र पदच्छेदः अस्ति चैतन्यम् इव यः च अयम् अविच्छेदेन वर्तते आगमः तम् उपासीनः हेतुवादैः न बाध्यते इति अस्ति। अर्थात् तत्र स्पष्टमस्ति, स्पष्ट चैतन्यम् इव यः च अयम् अविच्छेदेन वर्तते आगमः तम् उपासीनः हेतुवादैः न बाध्यते इति पदच्छेदः। वयं तत्र अन्वयप्रकारं पश्यामः। अन्वयप्रकारम् उक्त्वा अग्रे गच्छामः। तत्र एवमस्ति, यश्च अयम् आगमः, तथा अन्वयः करणीयः। यः च अयम् आगमः, यः च अयम् आगमः इत्युक्ते तस्य आशयः एवमस्ति, सर्वैः स्वीकृतः आगमः एषः, तादृशः एषः आगमः इति। तदेव यः च अयम् आगमः इति तत्र श्रुति स्मृतिरूपः यः आगमः सर्वैः स्वीकृतः सः आगमः इति। यः च अयम् आगमः इति, यः च इति पूर्वोक्त तत्सर्वं स्मारयितुमेव यः च अयम् आगमः इति प्रयोगः। यः च अयम् आगमः इति पूर्वोक्त सर्वं स्मरणीयमत्र। यः च जो बताया हुआ आगम इति तस्य अर्थः। तर्हि तस्य आशयः नाम पूर्वोक्त श्रुत श्रुति स्मृतिमूलक सर्वैः स्वीकृत आगमः इत्यर्थः। यः च अयम् आगमः चैतन्यमिव तिष्ठति। तत् चैतन्यस्य नाम वैशिष्ट्यं नाम किमस्ति? चैतन्यं नाम तत् किमस्ति? चैतन्यमिव इति। चैतन्यमिव इत्युक्ते तद् अनाद्यनन्त चेतनस्वरूपेण इत्यर्थः, अविच्छेदः इत्यर्थः। तस्य चैतन्यमिव किमस्ति? पुरुषाणां यत् सृष्टिः अस्ति, पौरुषेयं यदस्ति तस्य वस्तुतः आद्यन्तत्वं भवति। यत् पौरुषेयं भवति तस्य आद्यमपि भवति, तस्य आदिरपि भवति, तस्य अन्तः अपि भवति। अपौरुषेयस्य आदिरपि नास्ति, अन्तोऽपि नास्ति। तदेव वदति खलु कार्यं नित्यम् इति उच्यते। यत् कार्यम् इत्युच्यते तस्य आदि भवति, तस्य अन्तः भवति। परन्तु नित्यं यदस्ति तस्य तु तद् अनादि भवति। अनादिनिधनं ब्रह्म इति अस्माभिः दृष्टं पूर्वम्। अनादिनिधनं ब्रह्म इति तदेव तत्र चैतन्यमिव अस्ति। चैतन्यम् इत्युक्ते तत्र एषः आशयः अस्ति यत् अनाद्यनन्त चैतन्यरूपेण चेतनारूपेण वर्तते इति। तस्य आदिरपि नास्ति, अन्तोऽपि नास्ति। तर्हि यः च अयम् आगमः चैतन्यम् इव तिष्ठति। तत् चैतन्यमिव इति चैतन्यं नाम अपौरुषेयमस्ति। तर्हि चैतन्यमिव इत्युच्यते चेत् तस्य आशयः चैतन्यमिव इत्युच्यते चेत् तस्य आशयः अस्ति एतदपि किम् अस्ति? अपौरुषेयमिव अस्ति। अयम् आगमः अपि अपौरुषेयः इव। तस्य वैशिष्ट्यं नाम किमस्ति? चैतन्यस्य वैशिष्ट्यं नाम अविच्छेदेन वर्तते। अर्थात् आगमः अविच्छेदेन वर्तते। अविच्छेदेन इत्युक्ते किमस्ति? विच्छेदः न भवति तस्य। कदापि तद्
अविच्छेदः नाम अप्रामाण्यम्, अविच्छेदः नाम प्रामाण्यम् इत्यर्थः। अथवा अभङ्गुरेण इति, विच्छेदं विना, विच्छेदेन विना, तत् कदापि नास्ति इति नास्ति, सर्वमेवमेवं चलति। तत्र तत्र न प्रमाणं वा न विपर्यस्यति, अतः आगमः कदापि तत्र तस्य प्रमाणत्वं नास्ति इति वा तस्य विपर्ययः भवति इति वा नास्ति। तेन कारणेन आगमः स्वतः प्रमाणम् अस्ति, आगमानां स्वतः प्रमाणत्वम् अस्ति। तस्य प्रमाणीकरणाय अन्यस्य कस्यापि प्रमाणस्य आवश्यकता नास्ति। अविच्छेदः नाम प्रामाण्येन इति, अविच्छेदः नाम प्रामाण्यं, तेन स्वतः प्रामाण्यतया वर्तते आगमः। अविच्छेदेन वर्तते इत्युक्ते प्रामाणिकतया स्वतः प्रमाणतया च वर्तते इत्यर्थः आगमः। तस्य कदापि किं नास्ति, खण्डनं नास्ति, कस्यापि विपर्ययः नास्ति, विपर्ययः नास्ति, कदापि अप्रमाणता नास्ति, सन्देहः नास्ति। तेन कारणेन किमस्ति, तस्य कृते प्रमाणीकरणाय तर्कादीनाम् आवश्यकता नास्ति। एकनिमेषः, तर्कादीनाम् आवश्यकता नास्ति, एकनिमेषः। स्वतः प्रमाणः अस्ति, तत् स्वतः प्रमाणः अस्ति इति कृत्वा तद् किं भवति, अविच्छेदेन वर्तते। अर्थात् आगमस्य स्थितिः कीदृशी अस्ति, आगमस्य स्थितिः अविच्छेदेन वर्तते। यश्च अयम् आगमः चैतन्यम् इव अविच्छेदेन वर्तते इति अर्थः। तस्य कदापि किं नास्ति, तस्य कदापि किम् अप्रमाणिकता नास्ति, विच्छेदः नास्ति इत्यर्थः। तदनन्तरं तर्हि एवमस्ति, यश्च अयम् आगमः, यश्च अयम् आगमः कथं तिष्ठति इत्युक्तं चैतन्यम् इव अविच्छेदेन वर्तते इति उक्तम्। यश्च अयम् आगमः चैतन्यम् इव अविच्छेदेन वर्तते। तदनन्तरं पुनः तस्य द्वितीय पंक्ति, तत्र किमस्ति, तम् इति पुनः। तर्हि आगमविषये प्रतिपादितं, यश्च अयम् आगमः चैतन्यम् इव अपौरुषेयम् इव अविच्छेदेन वर्तते इति आगमविषये। तम् इत्युक्ते तम् आगमम्, तम् इति तत्र तम् इति शब्दस्य तम् आगमम् इत्यर्थः स्वीकरणीयः। तम् आगमम् ब्राकेट् मध्ये करणीयं तत्, कारणं तत्र तम् इत्येव उक्तमस्ति। तम् आगमम् अर्थात् स्वयं प्रमाणरूपं तम् सः आगमः स्वयं प्रमाणता अस्ति। तस्य तादृशम् आगमम् उपासीनः इति अपरः शब्दः। उपासीनः अर्थात् तस्य अनुसारं तम् अनुसृत्य यः प्रवर्तते सः उपासीनः, आगमानुरोधेन प्रवर्तमानः, आगमानुरोधेन प्रवर्तमानः इत्यर्थः। तम् उपासीनः अर्थात् तम् आगमं वैयाकरणः उपासते, अर्थात् तस्य उपासना विषयः अस्ति सः, अर्थात् तम् अनुसृत्यैव सः प्रवर्तते। कः? वैयाकरणः। वैयाकरणस्य सिद्धान्तः नाम तम् आगमम् अनुसृत्यैव भवति। तदेव तम् आगमम् अनुसृत्य यः प्रवर्तते सः वैयाकरणः, सः उपासीनः वैयाकरणः। उपासीनः इति शब्दस्य विवरणं कृतं मया। आगमानुरोधेन प्रवर्तमानः उपासीनः, विश्वासः यस्य अस्ति तत्र सः। हेतुवादैः नाम तार्किकाणां वादैः, अर्थात् शुष्कतर्कवादैः, शुष्कतर्कैः किं न बाध्यते। तस्य कथि सः न्यायात् पथो न विचाल्यते इत्यर्थः। न बाध्यते इत्युक्ते सः न्यायात् न किं भवति, न विचाल्यते, अर्थात् तस्मिन् मार्गे एव सः तिष्ठति, आगममार्गे एव सः तिष्ठति। तर्कवादेन तस्य परिवर्तनं न भवति।
न्यायादनपेतः इति प्रातःकाले वयं पठितवन्तः। न्यायादनपेतः न्याय्यं, धर्मादनपेतः धर्म्यं। तर्हि अत्रापि एवमस्ति, सः न्यायात् पथो न विचाल्यते, न्यायात् पथात् न विचलन्ति धीराः इति अस्ति। तदेव अत्रापि न बाध्यते इत्यस्य स एव अर्थः। वैयाकरणः तम् आगमम् अनुसृत्य प्रवर्तमानः अस्ति, तस्य कृते तदेव प्रमाणम्। अनन्तरं तस्य सर्वैः शिष्यैरपि तदेव अनुस्रियते। आगमः सार्वजनीनः भवति, आगमः सार्वजनीनः भवति, देशकालान् अतिवर्त्य तिष्ठति। तर्हि देशेन वा कालेन वा तस्य परिवर्तनं न भवति, देशकालातिवर्ती अस्ति तद्। आगमः सार्वजनीनः अस्ति, देशकालातिवर्ती अस्ति, अखण्डः अस्ति, अविच्छेदः अस्ति, तत् सर्वदा चलति, कदापि तस्य विच्छेदः नास्ति। हेतुवादविषये तु भिन्नमस्ति। हेतु अनुमानविषये तु तत्र तेषामेव वक्तारः ये सन्ति तेषां मध्ये एव मतभेदाः सन्ति। आगमविषये तथा नास्ति। तार्किकेषु तेषां विषये एव तेषां मतभेदाः। यदा अनुमानवादिनः तर्कवादैः ये कुर्वन्ति तेषां साङ्ख्यानां भिन्नं मतमस्ति, योगिनां भिन्नं मतमस्ति, नैयायिकानां भिन्नं, वैशेषिकानां भिन्नं, तेषां मध्ये तद् वयं पूर्वमपि दृष्टवन्तः। एकः पदार्थमिति वदति, अपरः परमाणु इति वदति, तद् भिन्नभिन्नं तद् वयं पूर्वं दृष्टवन्तः। तर्हि एवं तेषां मध्ये एव तर्कवितर्कादिकं भवति। वैयाकरणस्य अवितर्कितमस्ति एतत् सर्वम्। एतस्य आगमविषयः तु तर्केण तस्य बाधा न भवति, अवितर्कितमस्ति, स्वतः प्रमाणमस्ति। तेन कारणेन अयम् आगमः हेतुवादेन न बाध्यते इति एतस्य आशयः। न हेतुवादेन अयम् आगमः अपि न बाध्यते, आगमम् अनुसृत्य ये प्रवर्तमानाः तमपि न बाध्यते, तस्यापि बाधा नास्ति, उभयोरपि बाधा नास्ति। आगमस्यापि बाधा नास्ति, आगमानुसारम् आगमस्य उपासीनः वैयाकरणः तस्यापि कापि बाधा नास्ति, तमपि न बाध्यते। तर्हि स्वतः प्रमाणतया वर्तते इत्यपि उक्तम्, उपासीनः हेतुवादैः न बाध्यते इति तस्य अन्वयः अर्थः च। तावदेव तत्र विवरणं कर्तव्यमस्ति। अन्वयप्रकारं पुनरेकवारं पश्यामः। प्रथमपङ्क्तौ किम् उक्तम्? एषः चैतन्यमिव अविच्छेदेन वर्तते इति उक्तम्। द्वितीयपङ्क्तौ तम् अविच्छेदेन वर्तमानम् आगमम् उपासीनः वैयाकरणः अपि हेतुवादैः न बाध्यते इत्यपि उक्तम् इति तत्र अविच्छेदेन तिष्ठति इति एकं, तस्य बाधा नास्ति इति द्वितीयं। तर्हि पुनरेकवारम् अन्वयप्रकारः। यश्च अयम् आगमः चैतन्यम् इव अविच्छेदेन वर्तते, तम् आगमम् उपासीनः हेतुवादैः न बाध्यते। उपासीनः वैयाकरणः इति योजनीयं। तम् उपासीनः वैयाकरणः हेतुवादैः न बाध्यते, तस्य बाधा न भवति इत्यर्थः। तावदेव अस्ति। तदा वयम् अग्रे गच्छामः। पठामि अहम्, अनन्तरम् अग्रिमं चैतन्यमिव यश्चायम् अविच्छेदेन वर्तते आगमस्तमुपासीनो हेतुवादैर्न बाध्यते। अग्रिमः श्लोकः हस्तस्पर्शादिवान्धेन विषमे पथि धावता अनुमान प्रधानेन
अनुमानप्रधानेन विनिपातो न दुर्लभः। विनिपातो पातो न दुर्लभः। पुनरेकवारं हस्तस्पर्शादिवान्धेन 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 विषमे पथिदा धावता विषमे विषमे प्रतिधावता प्रतिधाव अनुमानप्रधानेन अनुमानप्रधानेन विनिपातो न दुर्लभः। विनिपातो न पातो दुर्लभः। न दुर्लभः। तर्हि तत्र एवमस्ति। इदानीं वयम् अग्रे गच्छामः। तत्र विषयः एवमस्ति, आगमस्य तर्कात् बलवत्वम् उक्त्वा आगम अनपेक्षाद् अनुमानाद् धर्माधर्मादि विषये प्रवर्तमानस्य दण्डमाह। इत्युक्ते किमस्ति, तदेवम् आगमस्य तर्कात् बलवत्वम् उक्त्वा आगमस्य तर्कापेक्षया बलवत्वम् अस्ति इति पूर्वं प्रतिपादितम् अस्माभिः। आगमस्य तर्कापेक्षया बलवत्वम् अस्ति, बलवत् अस्ति आगमम्। तदनन्तरम् अग्रे आगम अनपेक्षाद् यत्कोऽपि वा भवतु, यदि आगमस्य अपेक्षां न करोति, यः कोऽपि आगमस्य अपेक्षां न कृत्वा, तदेव आगम अनपेक्षाद् अनुमानात् आगमं त्यक्त्वा अनुमानं स्वीकरोति प्रमाणरूपेण, अनन्तरं धर्माधर्मादि विषये प्रवर्तते। अर्थात् आगम अनपेक्षाद् अनुमानात् धर्माधर्मादि विषये प्रवर्तमानस्य, अर्थात् धर्माधर्म विषये सः अनुमानेन प्रवर्तनं करोति। धर्माधर्म विषये अनुमानेन प्रवर्तनं करोति चेत् तस्य कीदृशं दण्डं भवति, तस्य जीवने किं भवति इति विषये अग्रे प्रतिपादयति। तदेव एतस्याः कारिकायाः अवतारिका एवमस्ति। अर्थात् एवमेवम् उक्त्वा आगमस्य, तदेवम् आगमस्य तर्कात् बलवत्वम् उक्त्वा तर्कापेक्षया हेतुवादापेक्षया अथवा अनुमानापेक्षया आगमप्रमाणस्य महत्त्वं प्रतिपाद्य बलवत्वं प्रतिपाद्य आगमानपेक्षाद् अनुमानाद् धर्माधर्मादि विषये प्रवर्तमानस्य दण्डमाह। आगमं न स्वीकृत्य अनुमानं स्वीकृत्य तेन आधारेण हेतुवादेन धर्माधर्म विषये प्रवर्तमानस्य तत्र दण्डं, तर्हि दण्डविषये तत्र तस्मिन् विषये इदानीं प्रतिपाद्यते। तदर्थम् इयं कारिका तत्र कृता आचार्येण। तत्र पश्यामः। हस्तस्पर्शादिवान्धेन विषमे पथि धावता अनुमानप्रधानेन विनिपातः न दुर्लभः इति अस्ति। हस्तस्पर्शाद् इव अन्धेन विषमे पथि धावता अनुमानप्रधानेन विनिपातः न दुर्लभः इति पदच्छेदः। इति तस्य श्लोकस्य पदच्छेदः भवति। तत्र किमस्ति, पुनरेकवारं हस्तस्पर्शाद् इव अन्धेन विषमे पथि धावता अनुमानप्रधानेन विनिपातः न दुर्लभः इति उक्तं तत्र। एवमस्ति। अर्थात् आशयः एषः एवमस्ति, यस्य कस्यापि वा भवतु तस्य यथार्थता वस्तुतत्त्वम् आगमाधिष्ठितं विना आगमाधिष्ठितमेव अस्ति, तद्विहाय यदि करोति तर्हि ऊहेण वा तर्केण वा करोति, तस्य तु दण्डः भवति इति तस्य उदाहरणेन प्रतिपादयति। तत्र पश्यामः अन्वयप्रकारं। विषमे पथि, विषमे इत्युक्ते दुर्गमे, यत्र काननमार्गे वा यत्र कुत्रापि यत्र विषममार्गः भवति, दुर्गममार्गः अस्ति, यत्र गर्ताः भवन्ति, उन्नतत्वं भवन्ति, तत्र तादृशमार्गः, कठिनः मार्गः
विसम इति विषम, सममार्गः नास्ति, विषममार्गः इत्युक्ते दुर्गमः मार्गः। तर्हि दुर्गमे, विषमे इत्युक्ते दुर्गमे, पथि इत्युक्ते मार्गे, गिरिमार्गः, गिरिमार्गः इत्यादिकं स्थानमस्ति खलु। यदा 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 पर्वतप्रदेशः भवति तत्र यः मार्गः भवति तादृशमार्गः, तत्र विषमः भवति मार्गः, समानता न भवति, हाईवे नेशनल हाईवे इव न भवति। तत्र कश्चन अन्धः गच्छति इति चिन्तयतु, कश्चन अन्धः तत्र गच्छति, विषमे पथि गच्छति, केन, कोऽपि तेन सह नास्ति, नेता, यः चक्षुष्मन्तं नेतारम् अन्तरेण, चक्षुष्मन्तं नेतारम् अन्तरेण, चक्षुष्मन्तं नेतारम् अन्तरेण इत्युक्ते तेन सह कोऽपि चक्षुष्मान् यः द्रष्टुं शक्नोति तादृशः कश्चन नेता, सहायकः नेतुं कोऽपि भवति तेन सह इति चेत् योग्यम्। अन्यथा तं विना गच्छति, अर्थात् तस्तेन सह चक्षुष्मान् कोऽपि नास्ति, नेता कोऽपि नास्ति, तं विहाय यदि गच्छति चेत् किं भवति, विषमे दुर्गमे पथि गिरिमार्गे हस्तस्पर्शात्, कश्चित् मार्गैकदेशं हस्तस्पर्शेन अवगम्य तत्प्रत्ययात् अपरमपि मार्गैकदेशं धावत कश्चन बृहतः हस्तस्पर्शं कृत्वा गच्छति सः। भवन्तः जानन्ति, ये अन्धाः गच्छन्ति ते किञ्चित् हस्तस्पर्शं कृत्वा, कदाचित् तेषां हस्ते कश्चन एकः दण्डः भवति, तं दण्डं स्वीकृत्य पुरतः एवमेव स्पर्शं कृत्वा ते गच्छन्ति। परन्तु कश्चन गच्छति एवं, सः किञ्चित् एवं चिन्तयति, किञ्चित् दूरं सः समतलप्रदेशेन गतवान्, मार्गः वस्तुतः विषमः मार्गः, परन्तु सः यदि अनुमानं करोति पुनः अग्रे, अरे एवमेव स्यात् अग्रे पूर्णम् इति कृत्वा तेन मार्गेण सः धावितुम् आरब्धं करोति चेत् तस्य तु पतनं निश्चितमेव भवति। मार्गः विषमः मार्गः, परन्तु सः किञ्चित् दूरं गतवान्, तर्हि सः किं चिन्तयति, अग्रेपि एवमेवं भवति इति तर्कं करोति, अनुमानं करोति, एवमेवं समं स्यात् इति तर्कं कृत्वा किञ्चित् कञ्चित् मार्गदेशं हस्तस्पर्शेन अवगम्य तत्प्रत्ययात् तज्ज्ञानेन अपरमपि मार्गैकदेशं धावत, त्वरया गच्छत, धावत इत्युक्ते त्वरया गच्छत। किञ्चित् दूरं सः किं कृतवान्, किञ्चित् मार्गैकदेशं हस्तस्पर्शेन अवगतवान्, सम्यक् अस्ति। पुनः तस्य ज्ञानस्य आधारेण किं करोति, अनुमानं तदेव अस्ति खलु, यदा महानसे अग्निः धूमः अस्ति तत्र अग्निः अपि अस्ति, तर्हि सर्वत्र धूमः अस्ति सर्वत्र अग्निः अस्ति इति अनुमानम्। एवमेवम् अत्रापि एतावत् दूरं सम्यक् अस्ति इति कृत्वा अग्रिमभागः अपि सम्यक् भवेत्, हेतुः किमस्ति, अत्र सम्यक् अस्ति इति कृत्वा यदि कोऽपि गच्छति तर्हि किं भवति, तत्प्रत्ययात् अपरमपि मार्गैकदेशं धावता मार्गैकदेशम् अग्रे, अर्थात् हस्तस्पर्शात् मार्गैकदेशं ज्ञात्वा धावता अन्धेन इव, अर्थात् वेगेन गच्छता अन्धेन इव, अर्थात् वेगेन गच्छता अन्धेन इव। सः इत्युक्ते सः तादृशः अस्ति, सः किं अवगन्तुं शक्नोति, सः यदि एवं गच्छति चेत् अन्धेन इव, तत्र उपमानरूपेण वदति, अन्धेन इव गच्छति चेत् किं भवति, अन्धेन इव अनुमानप्रधानेन विनिपातः न दुर्लभः, अनुमानप्रधानेन विनिपातः न दुर्लभः इति। अर्थात् यदि एवं कोऽपि गच्छति अनुमानप्रधानेन, तर्कस्य प्राधान्येन यदि गच्छति तर्हि किं भवति, तत्र तु किं भवति, विनिपातः दुर्लभः। यदा अन्धः तु विनिपातः भवति, एवं धर्माधर्मविषये अपि आगमप्रमाणं त्यक्त्वा अनुमानप्रमाणेन यः कार्यं करोति प्रवर्तते तस्यापि किं भवति, तस्यापि विनिपातः न दुर्लभः इति। अर्थात् तस्यापि विनिपातः निश्चयेन भवति, अनिवार्यरूपेण भवति इत्यर्थः। अर्थात् यः
धर्माधर्मादि विषये आगम प्रमाणम् अनंगीकृत्य अनुमानादि प्रमाणं स्वीकृत्य यदि अग्रे गच्छति तस्य जीवनं पराजयः स्यात् इति भर्तृहरि अत्र उच्यते। कर्मणां दृष्टफलानि अदृष्टफलानि इति द्विविधानि कर्माणि सन्ति। दृष्टफलानि कर्माणि अपि भवन्ति, अदृष्टफलानि कर्माणि अपि भवन्ति। एतत् किञ्चित् दृष्टादृष्टफला इति वयं पूर्वं पठितवन्तः। भवन्तः स्मरन्ति, यदा वयं द्वितीयकारिकायां वा तृतीयकारिकायां वयं पठितवन्तः। तर्हि कर्माणि द्विविधानि, दृष्टफलानि अथवा दृष्टप्रयोजनानि, अदृष्टप्रयोजनानि। यदि दृष्टप्रयोजनमस्ति तर्हि अस्मिन् जन्मनि वयं यानि कर्माणि कुर्मः तस्य फलम् अस्मिन् जन्मनि एव प्राप्नुमः। तानि फलानि दृष्टफलानि। अदृष्टफलानि नाम परलोकं गत्वा अनुभवन्ति। तदा एव विश्वासः, श्रद्धा। तस्मिन् विषये मया सह मां न पृच्छतु किमपि, अहमपि न जानामि परलोके किम् अस्ति इति। तर्हि अत्र केवलम् एवं श्रद्धा अस्ति। यदा अत्र उत्तमकार्याणि भवति चेत् उत्तमफलानि प्राप्नोति, अन्यथा यदा यदा अदृष्टफलानि परलोकं गत्वा प्राप्नोति। एतत् सर्वम् अनुमानेन वा प्रत्यक्षेण वा वयम् अवगन्तुं न शक्नुमः। अनुमानेनापि अवगन्तुं न शक्यते, प्रत्यक्षेणापि एतत् अवगन्तुं न शक्यते। परलोकं गत्वा किं भवति इति वयं कथं जानीमः? तदा नास्ति। तत्र नियमाः भवन्ति। यदा यदा वयं जानीमः तत्र सर्वत्र नियमाः भवन्ति। यदा भक्ष्यनियमः अस्ति, गम्यागम्यनियमः अस्ति। वयं पतञ्जलेः महाभाष्ये वयं पठितवन्तः पस्पशान्निके। तत्र भक्ष्यनियमः क्रियते। तत्र एवमस्ति खलु, यदा भक्ष्यनियमः क्रियते, गम्यागम्यनियमः क्रियते। यदा एषा स्त्री गम्या, एषा स्त्री अगम्या, यदा यदा तदा अस्ति खलु, यदा स्त्रियः सर्वाः समानाः, परन्तु यदा पत्नी भिन्ना भवति, अपरस्त्री भिन्ना भवति, अन्यस्त्री भिन्ना भवति, तर्हि स्त्रीणां सर्वं समानमेव अस्ति सर्वत्र। परन्तु तत्र नियमः क्रियते आचार्यः, एषा एषा गम्या अस्ति, एषा अगम्या अस्ति इत्यादिकं सर्वं समानम् अस्ति चेदपि किमर्थम् एवं नियमः क्रियते? तर्हि तत्र दृष्टादृष्टप्रयोजनानि, दृष्टादृष्टफलानि सन्ति। एषः धर्मः, एषः अधर्मः। तेन किं भवति इति पृच्छति चेत् किम् उत्तरं वदामः वयं? तस्य उत्तरं नास्ति। तस्य उत्तरं नास्ति। कोऽपि वा स्वपत्नी अस्ति, तस्याः समीपं गच्छति योग्यं, स अपरत्रापि गच्छति चेत् तद् किमर्थम् अयोग्यम् इति वयं वक्तुं न शक्नुमः। तद् अस्माकं श्रद्धा, तद् अस्माकं धर्माधर्मचिन्तनं। तस्य कृते अनुमानं प्रमाणं नास्ति, तस्य कृते प्रत्यक्षप्रमाणं नास्ति। एवमेवं भक्ष्यनियमाः, भक्ष्यनियमे अस्ति, वयं सस्याहारं कुर्मः, वयं मांसाहारं कुर्मः, तर्हि केचन वदन्ति एतद् आहारः, एषः आहारः न करणीयः। अरे, आहारस्य उद्देशः नाम किमस्ति? बुभुक्षा निवारणमस्ति। तद् एतत् खादति चेदपि बुभुक्षा निवारणं भवति, तत् खादति चेदपि बुभुक्षा निवारणं भवति। तर्हि किमर्थम् एतत् खादनीयं तन्न खादनीयम् इति? धर्माधर्मनियमः। तत्रापि धर्माधर्मनियमः। तर्हि एतत् सर्वं वस्तुतः एतद् भवन्तः स्मरन्तु एकवारम्, एतत् सर्वं पस्पशान्निके चर्चा कृता अस्ति। एतस्मिन् विषये सर्वविषयेषु पस्पशान्निके चर्चा अस्ति। भक्ष्यनियमः, गम्यागम्यनियमः, तदेव तत्र कुत्र उच्यते इति अहं वदामि। यदा यदा पश्यतु, यदा यदा साधुशब्दानाम् असाधुशब्दानामपि प्रयोगेण अर्थबोधः जायते, तर्हि पुनः किमर्थं साधुशब्दस्यैव प्रयोगः करणीयः इति चर्चा अस्ति। तत्र वदति गम्यायामपि गम्या स्त्री अस्ति, अगम्या स्त्री अस्ति, उभयोरपि सर्वं समानं, सुखं समानं, सर्वं समानं। तर्हि पुनः गम्यायाम् इति अगम्यायाम् इति किमर्थं? भोजनम् अत्रापि भोजनं करोति, उदरपूरणं भवति, तदपि खादति, उदरपूरणं भवति। तर्हि किमर्थं पुनः भक्ष्यनियमः? एवं धर्माधर्म, तदर्थमेव उक्तं तत्र साधुशब्दप्रयोगेण धर्मः, असाधुशब्दप्रयोगेण धर्मः नास्ति इति। तद् तत्र शास्त्रपूर्वकप्रयोगेण शास्त्रेण धर्मनियमः क्रियते
इति महाभाष्यस्य पस्पशाण्डिकं स्मरतु एकवारम्। एताः सर्वाः चर्चाः पस्पशाण्डिके उक्ताः सन्ति, भवन्तः तदेकवारं द्रष्टुमर्हन्ति इति तावदेव। तर्हि अत्रापि एवमेव अस्ति, अनुमानेन वा एतेन न शक्यते एतत् सर्वं। तत्र एवं भवति, यदा भवन्तः यदि अनुमानप्रधानेन गच्छति तत्र एतत् साधु एतत् असाधु, एषः धर्मः जेषः अधर्मः, एतत् सत्यम् एतत् असत्यम् इत्यादि सर्वाः अपि व्यवस्थाः आगमाधिष्ठिताः सन्ति, ननु अनुमानाधिष्ठिताः इति एतस्य। तत्र तादृश अधिष्ठानम् अस्ति आगमः। तम् आगमं पार्श्वे स्थापयित्वा यदि भवन्तः अनुमानप्रमाणं स्वीकृत्य अग्रे गच्छन्ति चेत् यदा विषमे पथि धावतः अन्धेन इव भवतामपि विनिपातः तु निश्चितः। तत्र अस्माकं जीवने तत्र पराजयः भवति इति आचार्यः तत्र प्रतिपादयति। एतावदेव एतस्मिन् विषये वक्तव्यमस्ति। पुनरपि